कारकाणां भावनान्वये नियमः तादृशनियमे सत्येव ओदनस्य पाकः इत्यत्र षष्ठी स्यात्, कर्मषष्ठी स्यात्। एवं कुतः इति आशंका भवति। तत्र समाधानरूपेण व्याकरणेन यानि शब्दरूपाणि निष्पाद्यन्ते येषां भावनायामेव अन्वयः, एवञ्च भावनायाम् अन्वये एव साधुत्वं, तेषाम् अत्र प्रतिपादनं क्रियते। तत्र कारिका अवतार्यते। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमो वतिः धातुसम्बन्धाधिकारनिष्पन्नम् असमस्तनन् तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वम् अष्टकस्यास्य क्रिययैव अवधार्यताम्। एवञ्च कारिकाद्वयेन भावनायां यानि शब्दरूपाणि व्याकरणनिष्पादितानि अन्वयन्ति इति प्रतिपादितम्। तत्र प्रथमं सम्बोधनान्तस्य क्रियायाम् अन्वयः इत्युच्यते। तत्र उदाहरणरूपेण उच्यते त्वं ब्रूहि देवदत्त इत्यादौ निघातानुरोधात्। समानवाक्ये निघात युष्मदस्मदादेशाः इत्यनेन समानवाक्ये एव तद्विधानात् कृष्णसारस्य आशयः अवगन्तुं शक्यते। त्वं ब्रूहि देवदत्त इत्यत्र अनुदात्तः देवदत्तशब्दे सर्वेषामपि अचाम् अनुदात्तः। कथं? तत्र अष्टमे अध्याये आमन्त्रितम् इति संज्ञा, आमन्त्रितमिति संज्ञा अस्ति। आमन्त्रितसंज्ञायाः यस्य आमन्त्रितसंज्ञा अस्ति तस्य निखातविधायकं सूत्रम् आमन्त्रितस्य च। तत्र पदात् परस्य पदस्य आमन्त्रितस्य सर्वमपि अनुदात्तं भवति इत्याशयः। वस्तुतः षष्ठे अध्याये एकं सूत्रमस्ति आमन्त्रितस्य च। तेन सूत्रेण आमन्त्रितस्य आदिः उदात्तः भवति। परन्तु अष्टमाध्याये उक्तेन आमन्त्रितस्य च इति सूत्रेण आमन्त्रितस्य सर्वमपि अनुदात्तं भवति, न तु आदेः उदात्तत्वम्। आमन्त्रितं किं? सम्बोधने प्रथमायाः एकवचनं सम्बुद्धिसंज्ञम्, एकवचनं सम्बुद्धिः इति सूत्रात्। सामन्त्रितम् इति सूत्रेण सम्बुद्धेः आमन्त्रितमिति संज्ञा अपि अस्ति। तस्य पदात् परस्य सर्वस्यापि अनुदात्तत्वम् उच्यते अष्टमाध्याये विद्यमानेन आमन्त्रितस्य च इति सूत्रेण। कुत्र इत्युक्ते निघातस्य विधानं, निघातो नाम अनुदात्तः, अनुदात्तस्य व्याकरणे विधानमस्ति। तद्वत् युष्मच्छब्दस्य अस्मच्छब्दस्य च वाम्नावादेः आदेशाः सन्ति। एवं निघातः यत्र विधीयते तत्र निघातविधानं समानवाक्ये एव। तद्वत्
युष्मदस्मदोः आदेशाः अपि समानवाक्ये एव। तत्र पदात् परस्य पदस्य सर्वस्यापि पदात् परस्य पदस्य आमन्त्रितस्य सर्वस्यापि स्वरस्य अचः अनुदात्तत्वं विधीयते आमन्त्रितस्य च इति अष्टमाध्यायस्य सूत्रेण। एवं तर्हि त्वं ब्रूहि देवदत्त, त्वं ब्रूहि देवदत्त इति पदसङ्घातस्य एकवाक्यत्वं चेदेव, एकवाक्यत्वम् अस्ति चेदेव देवदत्तस्य सर्वे अचः अनुदात्ताः भविष्यन्ति। कथं समानवाक्यत्वम्? अतः तत्र समानवाक्यत्वं वक्तव्यम्। तदेव उच्यते सम्बोधनपदं यच्च तत् क्रियायां विशेषणं वरदानि देवदत्तेति निघातोऽत्र तथा सति। यच्च सम्बोधनपदं तद् क्रियायामेव विशेषणं, क्रियायाः एव विशेषणं। त्वं ब्रूहि इत्यत्र ब्रूहि इति तिङन्तमस्ति। तत्र विद्यमानायां क्रियायां देवदत्त इत्यस्य सम्बोधनस्यापि अन्वयः। तद्वत् व्रजानि देवदत्त, अहं व्रजानि देवदत्त इत्यत्र देवदत्तस्यापि सम्बुध्यमानस्य देवदत्तस्यापि क्रियायामेव अन्वयः इति कृत्वा तत्र व्रजानि इति क्रियायां देवदत्त इत्यस्यापि अन्वयात् तस्य अपि समुदायस्य व्रजानि देवदत्त इति पदसमुदायस्य वाक्यत्वम्। अतः समानवाक्ये एव देवदत्त इति पदं भवति। अतः व्रजानि इति पदात् परस्य आमन्त्रितस्य देवदत्तस्य सर्वस्यापि अचः अनुदात्तः स्वरः भवति। तद्वदेव त्वं ब्रूहि देवदत्त इति पदसङ्घातस्य एकवाक्यत्वं। तत्र ब्रूहि इति पदात् परस्य आम्रेडितस्य देवदत्त इति पदस्य सर्वस्य अपि स्वरस्य अनुदात्तत्वं। पचति भवति देवदत्त इत्यादौ तु सूत्रभाष्यरीत्या एकवाक्यता सत्वात् स्यादेव निघातः। पचति भवति देवदत्तः, देवदत्त इत्यादौ पचति भवति देवदत्तः इत्यादौ सूत्रभाष्यरीत्या एकवाक्यता सत्वात् स्यादेव निघातः। कथमित्युक्ते एकवाक्यता कथं भवति? तिङन्तात् परस्य पदस्य तेन साकं पूर्वोक्ततिङन्तेन साकम् एकवाक्यता अस्ति वा? एकवाक्यता अस्ति। तिङ् अतिङः इति सूत्रं कृतवान् पाणिनिः। अतिङन्तात् परस्य तिङः इति प्रतिपादनेन, अतिङन्तात् परं तिङ् इति प्रतिपादनेन तत्र एकस्मिन् वाक्ये एकमेव तिङन्तं न अनेकं तिङन्तं भवितुमर्हति। एवञ्च यत्र अनेकं तिङन्तं भवति तदपि वाक्यं भवितुम् अर्हति इति सूत्रकारस्य मतं ज्ञातव्यम्। एवञ्च एकवाक्यता पचति भवति इत्यादीनाम् एकवाक्यता अस्ति। एकतिङ्वाक्यम् इति वार्तिककारः वदति।
ഏകതിങ് വാക്യം. ഏകം തിങ്ങന്തം യത്ര തത് ഏകതിങ് ഇതി വാർത്തകാരസ്യ മതം. തർഹി പചതി ഭവതി ഇത്യത്ര പചതി ഭവതി ഇത്യത്ര ഏകവാക്യത ന സ്യാത്. പചതി ഭവതി ദേവദത്ത ഇത്യത്ര ഏകവാക്യത്വം ന സ്യാത്. കിം കാരണം? തിങ്ങന്തദ്വയമസ്തി. एवञ्च एकं तिङन्तमेव वाक्ये भवति इति वार्तेकारस्य मतम् इति स्वीक्रियते. तर्हि तत्र यत्र तिङन्तद्वयमस्ति तस्य वाक्यत्वं न स्यात्. परन्तु एकतिङ् वाक्यम् इत्यस्य व्याख्यानं क्रियते. तदेव भूषसारे उच्यते. वस्तुतस्तु एकतिङ् विशेष्यकं वाक्यम् इति तदभिप्रायस्य हेलाराजीये वैयाकरणभूषणे अस्माभिश्च प्रतिपादितत्वात् तन्मतेपि भवत्येव इत्यवधेयम्. एकतिङ् वाक्यम् इति वार्तेकारः वदति. तत्र तिङ्य तिङन्तम् ഏകം തിങ്ങന്തം യസ്മിൻ തത് ഏകതിങ് തത് വാക്യമിതി ഏവ അർത്ഥഃ ന. തത്ര വിശേഷ്യത്വേന ഏകം തിങ്ങന്തം യസ്മിൻ തത് വാക്യമിതി ഏകതിങ് വിശേഷ്യകം വാക്യമിത്യാശയേന ഏകതിങ് വാക്യമിതി പ്രയോഗഃ ഇതി वाक्यपदीयस्य व्याख्याने हेलाराजीये उच्यते. तद्वत् भट्टोजीदीक्षितेन वैयाकरणभूषणेपि प्रतिपादितम्. अतः यत्र पचति भवति इत्यादि तिङन्तद्वयमस्ति. एवञ्च पचति भवति देवदत्तः इत्यस्यापि एकवाक्यत्वम् अस्ति एव. पुनः कृत्वर्थानाम् अपि भावनायाम् अन्वयः. यथा पूर्वमुक्तम् आमन्त्रितस्य भावनायाम् अन्वयः. तद्वत् कृत्वर्थानामपि भावनायामेव अन्वयः. कृत्वर्थाः प्रत्ययाः सन्ति संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच्. क्रियाभ्यावृत्तिगणने कृत्वसुच् संख्यायाः संख्याशब्देभ्यः कृत्वसुच् इति प्रत्ययः भवति. अर्थः कः? क्रियायाः अभ्यावृत्तेः आवर्तनस्य गणनं भवति. पञ्चशब्दात् कृत्वसुच् प्रत्ययः तदानीं रूपं पञ्चकृत्वः. पञ्चकृत्वो भुङ्क्ते अर्थात् पञ्चवारं भुङ्क्ते. षट्कृत्वः भुङ्क्ते षड्वारं भुङ्क्ते इत्यर्थः. तत्र कृत्वसुच् प्रत्ययान्तस्य कुत्र अन्वयः? कृत्वसुच् प्रत्ययः क्रियायोगे एव साधु भवति. यतः क्रियायाः अभ्यावृत्तिः इत्यर्थे एव. एवञ्च क्रियायाः अभ्यावृत्ति नाम पुनः पुनर्जन्म. ताम् अभ्यावृत्तिं द्योतयति कृत्वसुच् प्रत्ययः. एवं क्रियायाः अभ्यावृत्तिद्योतने विद्यमानः कृत्वसुच्. अतः कृत्वर्थस्य भावनायां क्रियायाम् अन्वये एव साधुत्वम्. कृत्वसुच् प्रत्ययस्य अर्थे सुच्च द्वित्रिचतुर्भ्यः सुच्च द्विः त्रिः चतुः. तत्रापि द्विः भुङ्क्ते त्रिर्भुङ्क्ते चतुर्भुङ्क्ते. द्विवारं भुङ्क्ते इत्यर्थे द्विर्भुङ्क्ते. त्रिः भुङ्क्ते त्रिवारं भुङ्क्ते
चतुः भुङ्क्ते चतुर्वारं भुङ्क्ते तत्र द्विः त्रिः इत्यादीनामपि क्रियायामेव अन्वयः क्रियायाः अभ्यावृत्तेः आवर्तनस्य द्योतकः भवति सुज अन्तः शब्दः। पुनः कारकाणाम् अपि क्रियायामेव अन्वयः। कथं? कारके इत्यधिकारे एव कारकाणि सर्वाण्यपि विहितानि अपादानादाश्रित्य षड् कारकाणि विहितानि तत्र तत्र कारके इत्यधिकारसूत्रम् एवञ्च कारकशब्दस्य कोऽर्थः? तत्र कारकशब्दो हि क्रियापरः करोति कर्तृकर्मादि व्यपदेशान् इति कारकम्। एवञ्च कारकशब्दस्य व्युत्पत्तिः निष्पत्तिः एवं भवति करोति इति कारकम्। करोति किं करोति? कर्तृकर्मादि व्यपदेशान् करोति। कर्ता कर्म इत्यादि विशेषसंज्ञाः करोति क्रिया करोति। यतः क्रियायाम् अन्वयः भवति इत्यतः एवं संज्ञा। एवञ्च क्रियायाः सम्पादने ये भागभागिनः पदार्थाः तेषामेव कारकसंज्ञा। पचति इति भवति तर्हि तत्र विक्लित्तिः सम्पाद्यते। विक्लित्तिसम्पादनार्थं क्रिया भवति। एवञ्च विक्लित्तिसम्पादने कार्ये कर्तुः व्यापारः अस्ति। विक्लित्तेः आश्रयस्य ओदनस्य अन्वयः अस्ति। पुनः अग्निना पचति इति तर्हि अग्नेः अपि तत्र व्यापारः अस्ति। एवं सर्वत्रापि अपादानस्य यत्र अपादानमस्ति तत्र अपादानस्यापि वृक्षात् पतति इत्यत्र वृक्षादिति वृक्षस्य पतनक्रियाद्वारा पतनक्रियायाम् अन्वयः। पतनक्रिया निष्पादनं वृक्षस्यापि प्रयोगेण वृक्षस्यापि भागेन भवति। एवञ्च क्रियायाः निष्पत्तौ ये पदार्थाः भागभागिनः तेषां कारकमिति संज्ञा। क्रियायाः निष्पादने यद्यद् भाग भवति तद् कारकम्। अत एव सर्वत्रापि कारकप्रतिपादनसूत्रेषु कारके इति अनुवर्तते। तत्र कारकशब्दस्य वचनविपरिणामेन वचनविपरिणामेन एवं कारकमित्यस्य विभक्तिविपरिणामेन कारकम् इति योजयामः। एवं स्वतन्त्रकर्ता स्वतन्त्रः कारकं कर्ता भवति। साधकतमं करणं क्रियानिष्पत्तौ साधकतमं कारकं करणं भवति। कारके इत्यस्य सप्तमी विभक्तिः अस्ति। एवञ्च क्रियायाम् अन्वितं
तत् साधकतमं करणं भवति। क्रियायाम् अन्वयी कर्ता अन्वयी भवति, सः कारकं भवति। कारकम् एवञ्च क्रियायाम् अन्वयी कारकं कर्ता, क्रियायाम् अन्वयी साधकतमं साधनं करणं भवति। एतादृशरीत्या अर्थः ज्ञेयः। एवञ्च क्रियान्वयिनामेव कारकसंज्ञा इति भाष्ये स्पष्टम्। सम्बोधनान्तं कृत्वोऽर्थाः कारकं तदनन्तरं प्रथमो वतिः। सम्बोधनान्तं कृत्वोऽर्थाः कारकं तदनन्तरं प्रथमो वतिः। वतिप्रत्ययः तद्धितप्रत्ययः अस्ति वतिः। तत्र वतिप्रत्ययस्य विधायकं सूत्रद्वयं वयं जानीमः। तेन तुल्यं क्रिया चेत् वतिः एकम्। अपरन्तु तत्र तस्यैव इति वतिः। तत्र प्रथमः वतिः तेन तुल्यं क्रिया चेत् वतिः इति वतिप्रत्ययस्य अर्थः कुत्र अन्वेति? क्रियायामेव अन्वेति। तत्र वत् इति प्रत्ययस्य सादृश्यम् अर्थः। सादृश्यं कथं भवति? तत्र सादृश्यं नाम क्रियान्वयित्वेन सादृश्यं, क्रियाद्वारा सादृश्यं। ब्राह्मणवद् अधीते क्षत्रियकुमारः। तत्र ब्राह्मणाः यथा अध्ययनं कुर्वन्ति तथा क्षत्रियकुमारः अध्ययनं करोति। एवञ्च अध्ययनस्य सादृश्यमस्ति। एवञ्च क्रियाद्वारा एव ब्राह्मणक्षत्रियोः सादृश्यम्। एवञ्च वतिप्रत्ययस्य अर्थः सादृश्यं क्रियायामेव अन्वेति। अतः प्रथमः वतिः। द्वितीयः वतिः अस्ति, तत्र तस्यैव इति सूत्रेण विहितः। एवं मथुरावत् पाटलिपुत्रे प्राकारः। मथुरायां प्राकारः अस्ति। मथुरायां यथा प्राकारः तद्वदेव पाटलिपुत्रे प्राकारः। मथुरायाम् इत्यनेन वतिप्रत्ययस्य अर्थस्य सादृश्यस्य अन्वयः। तत्र क्रियायाम् अन्वयः नास्ति। अतः एव प्रथमो वतिः इत्युक्तम्। तत्र भूषणसारे उक्तं प्रथमो वतिः तेन तुल्यं क्रिया चेत् वतिः इति विहितः। तत्र यत् तुल्यं सा क्रिया चेत् इति उक्तत्वात् इदानीं स्पष्टमेव प्रतिपादितम्। पुनः भूषणसारे धातुसम्बन्धविषये उच्यते। धातुसम्बन्धे प्रत्ययाः इत्यधिकारे ये प्रत्ययाः विहिताः तेषां विषये। धातुसम्बन्धाधिकारे धातुसम्बन्धे प्रत्ययाः इत्यधिकृत्य तेषां विधानात् तत्र विहितानां प्रत्ययानामपि धात्वर्थव्यापारे एव अन्वयः। धातुसम्बन्धे प्रत्ययाः इत्युक्ते धातुनः परं प्रत्ययाः भवन्ति। तस्मिन् अधिकारे केचन प्रत्ययाः विहिताः।
एवञ्च धातुसम्बन्धे इत्यस्य धात्वर्थेन सम्बन्धे इत्यर्थः। एवञ्च धात्वर्थेन सम्बन्धे सति एते प्रत्ययाः साधवः भवन्ति। अन्यकालेषु विहिताः प्रत्ययाः मुख्यक्रियापदस्य धातोः यः अर्थः तत्र प्रत्ययस्य यः कालः अस्ति तस्मिन् काले यथा तत्र यत्र कुत्रापि चतुर्प्रत्ययान्तस्य शब्दस्य प्रयोगः अस्ति। इदानीं पठन् आस्ते तर्हि तत्र पठन् इति वर्तमानकाले एव, आस्ते इत्यपि वर्तमानकाले एव। परन्तु अधीयानः वत्स्यति शानजन्तं तत्र आत्मनेपदधातुः इति आत्मनेपदी भवति धातुः इति शानजन्तं तद्वत् पठन् वत्स्यति शत्रन्तप्रयोगः। शत्रन्तस्य शानजन्तस्य च तत्र वर्तमानकाले विहितत्वम् अस्ति, परन्तु वत्स्यति इति भविष्यत्काले। इदानीं यस्मिन् काले विहितः ततो अन्यस्मिन् काले तस्य अर्थः अन्वेति। अर्थात् वसुधातोः अर्थः व्यापारः अस्ति, तस्य व्यापारस्य अवच्छेदकः कालः भविष्यत्कालः वत्स्यति इत्यत्र। पठन् इत्यत्र चतुर्प्रत्ययेन साकं धातुः, चतुर्प्रत्ययपरः धातुः वसुधातुः पठुधातुः। पठन् इत्यस्य वस्तुतः वर्तमानकालावच्छिन्न पाठ आश्रयः, पाठक्रियाश्रयः कर्तार्थः। परन्तु वत्स्यति इत्यस्य कालः भविष्यत्कालः, अतः तत्र पठन् इत्यस्यापि पठुधातोः अर्थः भविष्यत्कालावच्छिन्नः एवं स्वीकर्तव्यम्। एवं तादृशरीत्या यस्मिन् काले प्रत्ययाः विहिताः तस्य अन्वयः अन्यस्मिन् काले तत्र प्रधानतिङन्तं यदस्ति प्रधानक्रिया या अस्ति तस्याम् एव अन्वयः। एवं पुनः असमस्तनञ्इत्यस्य अर्थः न समस्तः असमस्तः इति न ब्राह्मणः अब्राह्मणः इत्यत्र नञ् समस्तः भवति, परन्तु तत्र समासस्य विकल्पात् न ब्राह्मणः इति वाक्यमपि स्यात्। तत्र नञ् असमस्तः भवति, तस्य अन्वयः
उत्तरपदे एव। परन्तु समास अयोग्यः नञ् कारिकायाम् असमस्तनञ् इति पदेन समास अयोग्यः नञ् एव उद्दिष्टः। कुत्र समास अयोग्यः नञ् अस्ति? प्रसज्यप्रतिषेधे यः नञ् सः समासायोग्यः, समासस्य योग्यः नास्ति। प्रसज्य क्रियागुणौ निषेधति, सः प्रसज्यप्रतिषेधः। प्रसज्यप्रतिषेधीयः नञ् न करोति न तिष्ठति इत्यादौ क्रियां प्रसज्य प्रतिषेधति। अतः तत्रत्य नञ् क्रिया प्रतिषेधे वर्तते। तस्य सः प्रसज्यप्रतिषेधीयः नञ् तस्य क्रियायामेव अन्वयः। तत्र समासः नास्ति, न गच्छति, तत्र न गच्छति न गन्तव्यम् इत्यादिषु प्रसज्यप्रतिषेधः अस्ति। न गच्छति इत्यत्र प्रसज्यप्रतिषेधः। अन्यस्य पैजुदासः इति संज्ञा। उत्तरपदेन यः नञ् भवति अब्राह्मणः इत्यादौ तस्य नाम पैजुदासः। प्रसज्यप्रतिषेधोऽसौ यत्र क्रियया सह नञ्, प्रसज्यप्रतिषेधोऽसौ क्रियया सह यत्र नञ्। पैजुदासस्तु विज्ञेयो यत्रोत्तरपदेन नञ्। प्रसज्यप्रतिषेधीय भवति क्रियया सह विद्यमानः क्रियान्वयी नञ्। उत्तरपदे अन्वयी नञ् पैजुदासः। तत्र पैजुदासः समासे भवति। तत्र पैजुदासीयः नञ् भवति तर्हि समासः विकल्पेन भवति। परन्तु प्रसज्यप्रतिषेधीयस्य नञः समासयोग्यत्वं नास्ति। इदानीं तादृशनञः असमस्तनञः प्रसज्यप्रतिषेधीयस्य नञः क्रियान्वये एव साधुत्वम् इत्युक्तं। तत्र मानाभावः इति केचित् वदिष्यन्ति। न त्वं पचसि न युवां पचसः चैत्रो न पचति घटो न जायते इत्यादौ क्रियाया एव निषेधप्रतीतेः एवं न वक्तव्यं। न च असमस्तनञः क्रियान्वये मानाभावः पूर्वपक्षस्य निषेधः। प्रमाणं नास्ति इति पूर्वपक्षः अस्ति। तर्हि एवं न च वक्तव्यं। किं कारणं? प्रमाणं किमस्ति? लोकव्यवहारस्य अनुभवस्य प्रमाणत्वं स्वीकर्तव्यं। न त्वं पचसि प्रयोगः अस्ति, न युवां पचसः प्रयोगः अस्ति, चैत्रो न पचति, घटो न जायते। त्वं पचसि, त्वं न पचसि। पचसि इत्यत्र क्रियायामेव निषेधस्य अन्वयः। तद्वत् न युवां पचतः, युवां पचतः विधिरूपः अर्थः। युवां न पचतः, न युवां पचतः, तत्र निषेधः। निषेधः कस्य? पाकव्यापारस्य। चैत्रः न पचति, तत् चैत्रः पचति इत्यत्र विधिरूपः अर्थः।
चैत्र न पचति इत्यत्र निषेधरूपः अर्थः। एवञ्च निषेधः कस्य पचति इत्यत्र विद्यमानस्य व्यापारस्य। खडः जायते एवञ्च जनिधातोः अर्थभूते व्युत्पत्तौ अर्थभूतव्युत्पत्तौ अन्वयः खडस्य खडः जायते एवञ्च उत्पत्त्याश्रयः तत्र घटः। घटो न जायते न इत्यस्यापि जायते इत्यत्र अन्वयः। जायते इत्यत्र अन्वयः अतः न जायते एवञ्च तादृशव्यापारस्य उत्पत्तौ यः व्यापारः अस्ति तस्य व्यापारस्य निषेधः न जायते। सर्वत्र एवञ्च निषेधः प्रतीयते व्यापारस्य क्रियाया एव निषेधप्रतीतेः। अतः एव विद्यमानेऽपि घटे तादृशप्रयोगः। घटो न जायते इति प्रयोगः इदानीं घटः अस्ति तर्हि तत्रापि घटो न जायते इति प्रयोगः भवति। कस्मात् तत्र तादृश उत्पत्त्यनुकूलः व्यापारः नास्ति इत्यतः। यदि घटे न इत्यस्य अन्वयः तर्हि घटः तत्र न भवेत्। वस्तुतः घटः विद्यमानः तत्र इदानीं घटस्य उत्पत्तिः न भवति, पूर्वमेव उत्पत्तिः आसीत्, घटः इदानीं वर्तते। एवञ्च घटो न जायते इति प्रयोगः तत्र कर्तुं शक्यते। यतः न इत्यस्य घटेन अन्वयः तत्र घटाभावः न उच्यते, परन्तु उत्पत्तिरूप व्यापाराभावः तत्र उच्यते। न हि तथा च घटो नास्ति इत्यत्रापि अस्तित्वाभावः एव बोध्यते। घटो नास्ति इति प्रयोगः। अस्ति इत्यत्र सत्ता अर्थः। एवञ्च सत्तानुकूलः व्यापारः घटो नास्ति इत्यत्र घटसत्तानुकूलव्यापारः निषिध्यते। एवञ्च तात्वर्थभेदम् एवञ्च तत्र उभयत्रापि तात्वर्थे एव भेदः। घटः न जायते, घटः नास्ति इति प्रयोगद्वयेपि भेदः कः? तात्वर्थे भेदः। घटो नास्ति इत्यत्र घटस्य सत्ता नास्ति, अन्यत्र घटो न जायते इत्यत्र तत्र सत्तानुकूलः व्यापारः नास्ति। घटो नास्ति इत्यत्र घटाभावः एव अस्ति। घटो न जायते इत्यत्र घटः कदाचित् स्यात्, तत्रापि घटो न जायते इति प्रयोगः। एवम् धात्वर्थभेदेन भेदः। धात्वर्थभेदः एव तत्र उभयोः प्रयोगयोः। तथा च भूतले न घटः इत्यत्रापि अस्ति इति अध्याहार्यम्। भूतले न घटः इति प्रयोगः। कथम् अर्थनिर्णयः? अस्ति इति तिङन्तम् अध्याहार्यम्। एवञ्च तत्र सत्तायाः आश्रयः घटः। घटः सत्तायाः आश्रयरूपेण न वर्तते। एवञ्च तत्र अस्ति इत्यध्याहृत्य नञर्थस्य अभावस्य
അധ്യാഹൃതക്രിയാ വ്യാപാരേ അന്വേഹ പ്രകാരതാസംബന്ധേന നനർത്ഥവിശേഷകബോധേ ധാതുജന്യഭാവനോപസ്ഥിതേः हेतुत्वस्य क्लिप्तत्वात् एवं निषेधः कस्य एवं निषेध्यस्थले नन्यर्थस्थले नन्यर्थस्य विशेष्यत्वम् एवञ्च तत्र प्रकारतया अन्वेति धात्वर्थभावना एवञ्च प्रकारतासंबन्धेन ननर्थविशेष्यकबोधे धातुजन्यभावनोपस्थितेः हेतुत्वं क्लिप्तं भवति शास्त्रे। यत्र इदानीं पचति न पचति इत्यत्र नन् इत्यस्य अर्थः अभावः, नन्यर्थः अभावः, नन्यर्थनिषेधः भावनायाम् अन्वेति। पुनः तत्र भावनायाः प्रकारत्वं नन्यर्थस्य अभावस्य विशेष्यत्वम् एवञ्च ननर्थविशेष्यकशब्दबोधे प्रकारतासंबन्धेन धातुजन्यभावनोपस्थितिः हेतुः एवमेव स्वीक्रियते। एवं विस्तरशः वर्णनमस्ति नन्यर्थनिर्णये, शेषं नन्यर्थनिर्णये वक्ष्यते। भूषणसारकारः वदति नन्यर्थविषये अधिकतया नन्यर्थनिर्णये वक्ष्यते इति। पश्चात् वयं पठिष्यामः। यस्य च भावेन भावलक्षणम् अनन्तर पदार्थः क्रियान्वये एव साधुः तद्विषये उच्यते। तथा यस्य च भावेन षष्ठी च इत्युदितं द्वयम् इति कारिकया भूषणसारे उच्यते। यस्य च भावेन भावलक्षणमित्यत्र भावनार्थक भावशब्देन तद्योगे साधुत्वान्याख्यानलाभात् तद्वत् षष्ठी च अनादले इति तदग्रिमसूत्रेऽपि चकारात् यस्य च भावेन इत्यायाति इत्यर्थः। यस्य च भावेन भावलक्षणम् एवं यस्य धातोः एवञ्च धातोः आश्रयस्य यस्य भावेन व्यापारेण भावलक्षणम् अपरस्य भावस्य अपरस्याः भावनायाः लक्षणं भवति। तत्र लक्षक भावनायाः लक्षणभावनायाः आश्रयः यः अस्ति तस्माद् शब्दात् सप्तमी विभक्तिः। पुनः यः व्यापारः लक्ष्यते तस्य आश्रयः अन्यत्र अस्ति। एवं इदानीम् अधीयानेषु ब्राह्मणेषु अन्ये आगच्छन्। अधीयानेषु ब्राह्मणेषु
तत्र अन्येषु इदानीं छात्रेषु पठत्सु प्रौढाः गच्छन्ति। कस्मिन् अवसरे गच्छन्ति? छात्राः यस्मिन् अवसरे पठन्ति तस्मिन् अवसरे, यस्मिन् काले छात्राः पठन्ति। एवञ्च तत्र प्रौढानां गमनकालः कः? प्रौढानां गमनकालस्य लक्षणं छात्राणाम् अध्ययनकालः। एवञ्च तत्र सप्तमी भवति छात्रेषु अधीयानेषु इति। अधीयानाः छात्राः तेषाम् अध्ययनसमये एवञ्च छात्राणाम् अध्ययनव्यापारेण प्रौढानां गमनकालः लक्ष्यते। अतः लक्षकव्यापारः यत्र अस्ति तदाश्रयबोधकं यत् पदमस्ति तस्मात् सप्तमी यस्य च भावेन भावलक्षणम् इति सूत्रस्य एवमाशयः। एवं साधुत्वं भावनायाम् अन्वये एव। पुनः तादृशसप्तमी स्थाने षष्ठी अपि भवति इति, षष्ठी च अनादरे इति प्रत्ययविधाने उच्यते। षष्ठी च भवति कुत्र? एवं लक्षणवाचकात् शब्दात् सप्तमी यथा भवति तथा षष्ठी च भवति। एवञ्च षष्ठी वा भवतु सप्तमी वा भवतु अनादरे सति एवम् अनादरविशिष्टप्रधानक्रिया अस्ति। एवञ्च तस्याः क्रियायाः कालस्य बोधके कालस्य ज्ञापके शब्दे षष्ठी अपि योजयितुं शक्यते, षष्ठी प्रत्ययः अपि तत्र योजयितुं शक्यते, सप्तमी प्रत्ययः अपि योजयितुं शक्यते। रुदतः रुदति वा प्राव्राजित् इति प्रयोगः अस्ति। पुत्रादिकं रोदिति यस्मिन् अवसरे। एवञ्च कश्चन परिव्रजति अथवा प्रव्रजति, सर्वमपि परित्यज्य सन्यासं स्वीकरोति पिता। तस्मिन् अवसरे पुत्रादिकं रोदिति। एवञ्च पुत्रादेः रोदनम् अनादृत्य सः पिता सर्वमपि स्वपरिवारमपि परित्यज्य व्रजति। एवञ्च सः सन्यस्यति, सर्वमपि त्यक्त्वा गच्छति। तत्र पुत्रादेः अनादरः अपि तत्र विशेषतया अन्वेति परित्यागे। पुत्राणाम् अनादरविशिष्टपरिव्रजनम् अर्थः। तत्र गमनपरिव्रजनकाललक्षकशब्दात् अत्र रुदत् शब्दः। ततः षष्ठी अपि भवति, सप्तमी अपि भवति। पुत्रे रुदति
पिता परिव्रजति। पुत्रस्य रुदतः पिता परिव्रजति। रुदतः पुत्रस्य पुत्रादिकस्य पिता परिव्रजति। रुदति पुत्रे पिता परिव्रजति। उभयमपि साधु, परन्तु तत्र षष्ट्याः अन्वयः षष्ट्यर्थस्य षष्ट्यन्तस्य पदस्य अर्थस्य अन्वयः कुत्र अस्ति? क्रियायामेव अस्ति। क्रियान्वये एव साधुत्वम्। तत्र साधुत्वं पूर्वमुक्तं साधुत्वम् अष्टकस्य अस्य क्रियैव अवधार्यताम्। केषां साधुत्वम्? अष्टानां साधुत्वं। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोवतिः धातुसम्बन्धाधिकारनिष्पन्नम् असमर्थनन् तथा यस्य च भावेन षष्ठी च। एतेषां सर्वेषामपि साधुत्वं क्रियया एव, क्रियायाम् अन्वये एव। तत्स्वरूपं तु वक्ष्यते। साधुत्वं किमिति पश्चात् वक्ष्यते, तत्स्वरूपं वक्ष्यते। क्रियैव इत्यस्य कः आशयः? अयं भावः भूवादिसूत्रादिषु प्रायशः क्रियाशब्देन भावनाव्यपदेशात् तत्र तस्य सांकेतिकी शक्तिः। सांकेतिकी शक्तिः संकेतः, अनादिसंकेतः अस्ति। एवञ्च भूवादिसूत्रेषु क्रियाशब्दस्य व्यवहारः अस्ति। क्रियाशब्देन भावनायाः व्यपदेशः तत्र भवति। एवञ्च तत्र भूवादिसूत्राणां व्याख्यानादिषु क्रियाशब्देन भावनायाः एव व्यपदेशः। तत्र भावनार्थे क्रियाशब्दस्य संकेतः कृतः। संकेतः ईश्वरेच्छा वा अथवा आधुनिकेच्छा वा भवितुमर्हति। परन्तु तत्र पुरातनकालतः एव क्रिया इत्युक्ते व्यापारः एव उच्यते इति अनादिः संकेतः तत्र अस्ति। अनादिसंकेतेन क्रिया इत्युक्ते भावना व्यापारः एव ज्ञायते। अत एव संकेतेन शक्तिः बोधिता अस्ति। अनादिसंकेतेन व्यापारे एव क्रियाशब्दस्य शक्तिः उक्ता अस्ति। न तु फलांशे एव। फलांशेपि क्रिया इति व्यवहारः अस्ति। क्वचित् फलांशे क्वाचित् कः क्रियते इति यौगिकः प्रयोगः। यौगिकः प्रयोगः इत्युक्ते योगः अवयवयोगः, प्रकृतिप्रत्यययोगः। प्रकृतिप्रत्यययोगेन प्रकृतिप्रत्ययार्थयोः योगः भवति अवगमने। एवञ्च प्रकृतिप्रत्ययार्थयोः योगेन यः अर्थः सिद्ध्यति सः यौगिकः अर्थः। एवं प्रकृतिप्रत्ययार्थे शब्दस्य प्रयोगः भवति तर्हि सः शब्दः यौगिकशब्दः। न केवलं प्रकृतिप्रत्ययार्थयोगे, समासे पदद्वययोगेपि
यः अर्थः सिद्ध्यति सः अवयवार्थं स्वीकृत्य भवति तर्हि सः समस्तशब्दः अपि यौगिकः। अत्र क्रियते इति क्रिया इति यौगिकः प्रयोगः। क्रियते निष्पाद्यते उत्पाद्यते इति यौगिकः प्रयोगः। किं निष्पाद्यते किं क्रियते फलमेव क्रियते। एवं यौगिकशब्देन फलमर्थः। अतः तस्मिन् अर्थेपि क्रियाशब्दस्य क्वचित् व्यवहारः अस्ति, परन्तु संकेतेन अनादिप्रयुक्तसंकेतेन अर्थात् रूढ्या क्रिया इत्युक्ते क्रियायाः क्रियाशब्दस्य भावना एव अर्थः। तथा च संज्ञाशब्दस्य अनपेक्ष्यप्रवृत्तत्वेन बलवत्वात् भावनान्वय एव साधुता लिप्यते। भावनायाम् अन्वये एव साधुता भवति। संज्ञाशब्दानां संज्ञाशब्दाः नाम अवयवार्थं अवगणय्य रूढ्या अर्थः अस्ति यः सः तादृश अर्थवान् शब्दः संज्ञा भवति। एवञ्च संज्ञा भवति क्रिया इति तत्र अवयवार्थस्य चिन्ता नास्ति। अवयवार्थः क्वचित् गृह्यते तर्हि तत्र प्रकरणादिना रूढ्यर्थस्य त्यागः भवति। तादृशतात्पर्यम् अस्ति तर्हि अन्यत्र संज्ञाशब्दस्य अन्यत् किमपि अनपेक्ष्यप्रवृत्तत्वात् बलवत्तरत्वमस्ति। अतः भावना एव क्रियाशब्दस्य अर्थः भावनायामेव अन्वये पूर्वोक्तानाम् अष्टानां साधुता लिप्यते। पुनः वैदिकप्रयोगस्य दृष्टान्तेन संज्ञाशब्दस्य प्राधान्यं संज्ञाशब्देन अर्थनिर्णयः संज्ञा अस्ति इति कारणेन सांकेतिकी शक्तिः अस्ति इति कारणेन कथं स्वीकारः भवति इत्यपि प्रदर्श्यते। अत एव संज्ञाशब्दप्राबल्यात् रथन्तरम् उत्तराग्रन्थपठितऋक्सु एव गेयं न तु वेदे तदुत्तरपठ्यमानऋक्सु इति नवमे निर्णीतम्। रथन्तरम् इति साममन्त्रविशेषस्य संज्ञा अस्ति। एवं सामवेदमन्त्राणां गानं भवति। तत्र गानार्थं मन्त्राणां समूहाः सन्ति। तत्र योनिः इति संज्ञा। एवञ्च रथन्तरम् इति नाम येषां मन्त्राणाम् अस्ति ते मन्त्राः एकस्यां योनौ। रथन्तरं गायति इति तर्हि तत्र कुत्र इत्युक्ते उत्तरासु इति तत्र व्यवहारः अस्ति। तत्र सामगाने रथन्तरस्य गानम् उत्तरासु ऋक्सु तदानीं सन्देहः
തത്ര യസ്യാം യോനൗ രഥന്തരം പഠിതം തസ്യാം യോനൗ രഥന്തരാത് പരാഹ ഋചഃ സന്തി തത്ര രഥന്തരം പഠനീയമിതി വാ. തത്ര एवं तत्र रथन्तरा इति नामकरणेन रथन्तरमस्ति. केषाञ्चित् तेषां मन्त्रविशेषाणाम् उत्तरा इति संज्ञा अस्ति. एवञ्च उत्तरासंज्ञकानां मन्त्राणां पठनं वा तत्र मन्त्रेषु पठनं वा रथन्तरस्य. उत्तरा इति संज्ञा येषां मन्त्राणामस्ति तेषां मध्ये रथन्तरस्य पाठो वा. रथन्तरमत्र पठ्यते ततः परं ततः उत्तरं याः ऋचः सन्ति ताः अपि उत्तराः ऋचः. तत्र वा रथन्तरं पठनीयमिति सन्देहः. तत्र एतादृशसन्देहविषये यत्र सन्देहः आगच्छति तत्र तादृशसन्देहस्य निर्णयार्थं मीमांसाशास्त्रे नवमे लक्षणे विचारः अस्ति. तत्र एकैकस्य अध्यायस्य लक्षणमिति नाम. तत्र नवमे लक्षणे मीमांसायां नवमे अध्याये मीमांसायां जैमिनिना तत्र निर्णयः कृतः अस्ति. तत्र निर्णीतं मीमांसायां निर्णीतम्. कुत्र कृत्वङ्गत्वेन तत्र उत्तरा इति संज्ञा यासां ऋचाम् अस्ति तासामेव रथन्तरं गेयम्. न तु वेदे तदुत्तरपठ्यमान ऋत्सु तदुत्तरं पठ्यमानासु ऋत्सु न गेयम् इति नवमे निर्णीतम्. किञ्च फलांशोऽपि अनन्तरं फलांशस्य विषये अपि उच्यते. धात्वर्थः फलमस्ति. फलांशस्य कुत्र अन्वयः? फलांशोऽपि भावनायां विशेषणं कारकाण्यपि क्वचित् तथाभूतानीति गुणानां च परार्थत्वाद् असम्बन्धः समत्वात् स्यात् इति न्यायेन सर्वे सेवकाः राजानमिव भावनायामेव परस्परनिरपेक्षाणि अन्वयन्ति. तत्र मीमांसकानां कश्चन न्यायः गुणानां च परार्थत्वात् असम्बन्धः समत्वात् स्यात्. गुणाः परार्थाः एवञ्च द्रव्यार्थाः गुणाः सन्ति. एवञ्च गुणाः परस्परं विशेषणानि भवन्ति वा? नैव. एवञ्च परस्परमन्वयः नास्ति. गुणानां परस्परमन्वयः नास्ति. किं कारणं? गुणस्य एकैकस्यापि परार्थत्वात् एवञ्च परस्परसम्बन्धः गुणानां न इति मीमांसान्यायस्य अर्थः.
तत्र कथं लोकदृष्टान्तेन उच्यते, सर्वे सेवकाः राजानमिव। सर्वे सेवकाः राजानं सेवन्ते। एवञ्च सेवनं नास्ति। सर्वे सेवकाः राजानं सेवन्ते, न तु परस्परं सेवन्ते। एवञ्च राजानमेव ते आश्रयन्ति, परस्परनिरपेक्षाः भवन्ति। एवं कारकाणि अपि परस्परनिरपेक्षाणि भावनायामेव अन्वयन्ति। कारकाणि परस्परनिरपेक्षाणि भावनायामेव अन्वयन्ति। फलांशः अपि भावनायामेव अन्वयति। पुनः लोके अपरः दृष्टान्तः। न हि भिक्षुको भिक्षुकान्तरं याचितुमर्हति सत्यन्यस्मिन् अभिक्षुके इति न्यायेनापि फलं त्यक्त्वा भावनायामेव अन्वयन्तीति मीमांसकाः अपि मन्यते। मीमांसकानां धात्वर्थः फलं भवति, परन्तु फले अन्वयः भवति वा? कारकाणां धात्वर्थः फलं भवति, परन्तु फले अन्वयः कारकाणां भवति वा? नैव। मीमांसकाः अपि वदन्ति भिक्षुकः अन्यस्मिन् अभिक्षुके सति भिक्षुकान्तरं याचितुं न अर्हति। एकः भिक्षुकः याचकः अपरं याचकं न याचितुमर्हति। तद्वत् फलं व्यापारे एव विशेषणत्वेन अन्वयति, भावनायामेव धात्वर्थफलमन्वयति। अतः कारकाणि याचकस्थानीये फले न अन्वयन्ति। मीमांसकाः अपि एतत् अङ्गीकुर्वन्ति। एवञ्च विशेष्यतया कारकादिप्रकारकबोधं प्रति धातुजन्यभावनोपस्थितिः हेतुरिति कार्यकारणभावस्य क्लिप्तत्वात् यत्रापि पक्ता पाचक इत्यादौ भावनागुणभूता तत्रापि क्लिप्तकार्यकारणभावनानिरोधात् तस्यामेव अन्यः इत्यवसीयते इत्यादि भूषणे प्रपञ्चितम्। एवञ्च विशेष्यतया कारकादिप्रकारकबोधं प्रति विशेष्यतया धातुजन्यभावनोपस्थितिः हेतुः। अर्थात् शाब्दबोधे धात्वर्थभावनायाः उपस्थितिः अस्ति। धातुजन्या इत्युक्ते धात्वर्थभूता भावना, तस्याः उपस्थितिः। एवञ्च तस्याः एव विशेष्यतया भानं शाब्दबोधे। तत्र प्रकारतया बोधः भवति कारकाणाम्। एवञ्च विशेष्यतया कारकादिप्रकारकबोधं प्रति विशेष्यतया धातुजन्यभावनोपस्थितिः हेतुरिति कार्यकारणभावः फलितः। एवञ्च सः कार्यकारणभावः क्लिप्तः निश्चितः। अतः पक्ता पाचकः इत्यादौ भावना गुणभूता भवति। यतः पक्ता इत्यस्य तृच् प्रत्ययः तस्य अर्थः कर्ता भवति। पाचकः इत्यत्र नुल्, तत्रापि प्रत्ययस्य कृत्प्रत्ययस्य अर्थः कर्ता, तत्र भावना गुणभूता।
परन्तु तत्रापि क्लिप्तकार्यकारणभावानुरोधात् भावनायामेव कारकाणाम् अन्वेः इत्येव निर्णयः। एवञ्च एतत् सर्वं वैयाकरणभूषणे विस्तरेण निर्णीतम्। केचित्तु भूतले घटः देवदत्तो घटम् इत्यादौ अन्वयबोधाकाङ्क्षा निवृत्त्योः अदर्शनात् न तद्व्यतिरेकेण साधुत्वलाभः इत्याहुः। भूतले घटः देवदत्तो घटं तत्र अन्वयबोधः तद्वत् आकाङ्क्षायाः निवृत्तिश्च नास्ति। एवञ्च देवदत्तो घटम् इत्यत्र तिङन्तस्य क्रियापदस्य आवश्यकता अस्ति। आकाङ्क्षा भवति। एवञ्च आकाङ्क्षाशमनार्थं क्रियापदविवक्षणं। भूतले घटः इत्युक्ते अपि तत्र क्रियायाः आकाङ्क्षा अस्ति। अतः आकाङ्क्षानिवृत्तिः नास्ति एतस्मिन् प्रयोगे, अन्वयबोधमपि नास्ति। भूतले घटः देवदत्तो घटः इत्यादौ। एवञ्च तत्र अन्वयबोधस्य आकाङ्क्षानिवृत्तेश्च अदर्शनात् न तद्व्यतिरेकेण साधुत्वलाभः। एवञ्च तत्र व्यापारस्य भावनायाः व्यतिरेकेण साधुत्वलाभः नास्ति। अतः अपि क्रिया तत्र आवश्यकी इति।